श्री पंचमुख हनुमत् कवचम्। ॐ अस्य श्री पंचमुख हनुमत् कवच मन्त्रस्य ब्रह्मा ऋषिः, गायत्री छन्दः, पंचमुख विराट हनुमान देवता, ह्रीं बीजम्, श्रीं शक्तिः, क्रौं कीलकम्, क्रूं कवचम्, क्रैं अस्त्राय पटे इति दिग्बन्धः। श्रीगरुड उवाच। अथ ध्यानं प्रवक्ष्यामि शृणु सर्वाङ्गसुन्दरी। यत्कृतं देवदेवेन ध्यानं हनुमतः प्रियम्। पञ्चवक्त्रं महाभीमम् त्रिपञ्चनयनैर्युतम् बाहुभिर्दशभिर्युक्तम् सर्वकामार्थसिद्धितम्। पूर्वं तु वानरं वक्त्रम् कोटिसूर्यसमप्रभम् दंष्ट्राकराळवदनम् भ्रुकुटीकुटिलेक्षणम्। अस्यैव दक्षिणं वक्त्रम् नारसिंहम् महाद्भुतम् अत्युग्रतेजो वपुषम् भीषणम् भयनाशनम्। पश्चिमम् गारुडम् वक्त्रम् वक्रतुण्डम् महाबलम् सर्वनागप्रशमनम् विषभूतादिकृन्दनम्। उत्तरम् सौकरम् वक्त्रम् कृष्णम् दीप्तम् नपोपमम्। पादावसिंहवेदाल ज्वररोगादिकृन्दनम्। ऊर्ध्वम् दयाननम् घोरम् दानवान्तकरम् परम्। येन वक्त्रेण विप्रेन्द्र तारकाख्यम् महासुरम्। जघान शरणम् तत्स्यात् सर्वशत्रुहरम् परम्। ध्यात्वा पञ्चमुखम् रुद्रम् हनुमन्तम् दयानिधिम्। खड्गम् त्रिशूलम् खड्वाङ्गम् पाशमङ्कुशपर्वतम्। मुष्टिम् कौमोदकीम् वृक्षम् धारयन्तम् कमण्डलुम्। भिन्दिफालम् ज्ञानमुद्रा दशभिर्मुनिपुङ्गवम्। एतान्यायुधजालानि धारयन्तम् भजाम्यहम्। प्रेतासनोपविष्टम् तम् सर्वाभरणभूषितम्। दिव्यमाल्याम्बरधरम् दिव्यगन्धानुलेपनम्। सर्वाश्चर्यमयम् देवम् हनुमद्विश्वतोमुखम्। पञ्चास्यमच्युतमनेकविचित्रवर्णम् वक्त्रम् शशाङ्कशिखिरम् कपिराजवर्यम्। पीताम्बरादिमुकुटैरुपशोभिताङ्गम् पिङ्गाक्षमाद्यमनिशम् मनसा स्मरामि। मर्कटेशम् महोत्साहम् सर्वशत्रुहरम् परम्। शत्रुम् संहर माम् रक्ष श्रीमन्नापदमुत्तर। ॐ हरिमर्कटमर्कटमन्त्रमिदम् परिलिख्यति लिख्यति वामतले। यदि नश्यति नश्यति शत्रुकुलम् यदि मुञ्चति मुञ्चति वामतला। ॐ हरिमर्कटाय स्वाहा। ॐ नमो भगवते पञ्चवदनाय पूर्वकोपमुखाय सकलशत्रुसंहारणाय स्वाहा। ॐ नमो भगवते दक्षिणमुखाय करालवदनाय नरसिंहाय सकलभूतप्रमथनाय स्वाहा। ॐ नमो भगवते पञ्चवदनाय दक्षिणमुखाय पञ्चवदनाय पश्चिममुखाय गरुडाननाय सकलविषहराय स्वाहा। ॐ नमो भगवते पञ्चवदनाय उत्तरमुखायादिवराहाय सकलसम्पत्कराय स्वाहा। ॐ नमो भगवते पञ्चवदनाय ऊर्ध्वमुखाय हयग्रीवाय सकलजनवशङ्कराय स्वाहा। ॐ अस्य श्री पञ्चमुख वीर हनुमान् देवता हनुमान् इति बीजम् वायुपुत्र इति शक्तिः अञ्जनीसुत इति कीलकम् श्रीरामदूत हनुमत्प्रसादपूर्वकम् शनिपीडा परिहारार्थम् जपे विनियोगः। इति ऋष्यादिकम् विन्यस्य ॐ अञ्जनीसुताय अङ्गुष्ठाभ्याम् नमः। ॐ रुद्रमूर्तये तर्जनेभ्याम् नमः। ॐ वायुपुत्राय मध्यमाभ्याम् नमः। ॐ अग्निगर्भाय अनामिकाभ्याम् नमः। ॐ रामदूताय कनिष्ठिकाभ्याम् नमः। ॐ पञ्चमुख हनुमते करतलकरपृष्ठाभ्याम् नमः। ॐ अञ्जनीसुताय हृदयाय नमः। ॐ रुद्रमूर्तये शिरसे स्वाहा। ॐ वायुपुत्राय शिखायै वषटे। ॐ अग्निगर्भाय कवचाय हुम्। ॐ रामदूताय नेत्रत्रयाय वौषटे। ॐ पञ्चमुख हनुमते अस्त्राय फटे। ॐ पञ्चमुख हनुमते स्वाहा। इति दिग्बन्धः। ध्यानम्। वन्दे वानरनारसिंहककराट् क्रोधाश्ववक्त्रान्वितम् दिव्यालङ्करणम् त्रिपञ्चनयनम् ते दीप्यमानम् रुचा हस्ताब्जैरसिकेटपुस्तकसुधा कुम्भाङ्कुशाधीम् हलम् खड्वाङ्गमणिपूरहम् दशभुजम् सर्वारिवीरापहम्। मूलमन्त्रः ॐ श्रीरामदूताय आञ्जनेयाय वायुपुत्राय महाबलपराक्रमाय सीतादुःखनिवारणाय लङ्कादहनकारणाय महाबलप्रचण्डाय फाल्गुणसखाय कोलाहलसकलब्रह्माण्डविश्वरूपाय सप्तसमुद्रनिर्लङ्घनाय पिङ्गलनयनायामितविक्रमाय सूर्यबिम्बबलसेवनाय दुष्टनिवारणाय दृष्टिनिरालङ्कृताय सञ्जीविनि सञ्जीविताङ्गत लक्ष्मण महाकपिसैन्यप्राणदाय दशकण्ठविध्वंसनाय रामेष्टाय महाफाल्गुणसखाय सीतासहितरामवरप्रदाय षट्प्रयोगागम पञ्चमुखवीर हनुमन्मन्त्रजपे विनियोगः। ॐ हरिमर्कटमर्कटाय भं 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 वौषट् स्वाहा। ॐ हरिमर्कटमर्कटाय भं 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 फट् स्वाहा। हरिमर्कटमर्कटाय घें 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 मारणाय स्वाहा। ॐ हरिमर्कटमर्कटाय लुं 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 आकर्षित सकलसम्पत्कराय स्वाहा। ॐ हरिमर्कटमर्कटाय धं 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 शत्रुस्तम्भनाय स्वाहा। ॐ ढं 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 कूर्ममूर्तये पञ्चमुखवीर हनुमते परयन्त्र परतन्त्र उच्चाटनाय स्वाहा। ॐ कं खं गं घं ङं छं छं जं झं ञं टं ठं डं ढं णं तं थं दं धं नं पं फं बं भं मं यं रं लं वं शं शं सं हं लं क्षं ज्ञं स्वाहा। इति दिग्बन्धः। ॐ पूर्वकपिमुखाय पञ्चमुख हनुमते डं ढं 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 सकलशत्रुसंहारणाय स्वाहा। ॐ दक्षिणमुखाय पञ्चमुख हनुमते करालवदनाय नरसिंहाय ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः सकलभूतप्रेतदमनाय स्वाहा। ॐ पश्चिममुखाय गरुडाननाय पञ्चमुख हनुमते मं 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 सकलविषहराय स्वाहा। ॐ उत्तरमुखायादि वराहाय लं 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 नृसिंहाय नीलकण्ठमूर्तये पञ्चमुख हनुमते स्वाहा। ॐ ऊर्ध्वमुखाय हयग्रीवाय ऋं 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 रुद्रमूर्तये सकलप्रयोजननिर्वाहकाय स्वाहा। ॐ अञ्जनीसुताय वायुपुत्राय महाबलाय सीताशोकनिवारणाय श्रीरामचन्द्रकृपापादुकाय महावीर्य प्रमथनाय ब्रह्माण्डनाथाय कामदाय पञ्चमुख वीरहनुमते स्वाहा। भूत प्रेत पिशाच ब्रह्मराक्षस शाकिनी डाकिनी अंतरिक्ष गृहपर यंत्र परतंत्र उच्चाटनाय स्वाहा। सकल प्रयोजन निर्वाहकाय पंचमुख वीर हनुमते श्रीरामचन्द्रवरप्रदाय जं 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 झं झं स्वाहा। इदं कवचं पठित्वा तु महाकवचं पठेन्नरः। एकवारं जपेत् स्तोत्रं सर्वशत्रुनिवारणम्। द्विवारं तु पठेन्नित्यं सर्वसम्पत्करं शुभम्। चतुर्वारं पठेन्नित्यं सर्वरोगनिवारणम्। पञ्चवारं पठेन्नित्यं सर्वलोकवशङ्करम्। षड्वारं च पठेन्नित्यं सर्वदेववशङ्करम्। सप्तवारं पठेन्नित्यं सर्वसौभाग्यदायकम्। अष्टवारं पठेन्नित्यम् इष्टकामार्थसिद्धितम्। नववारं पठेन्नित्यं राजभोगमवाप्नुयात्। दशवारं पठेन्नित्यं त्रैलोक्यज्ञानदर्शनम्। रुद्रावृत्तिं पठेन्नित्यं सर्वसिद्धिर्भवेद्ध्रुवम्। कवचस्मरणेनैव महाफलमवाप्नुयात्। ॐ इति पञ्चमुख हनुमान् स्तोत्रं सम्पूर्णम्।